ब्रह्माण्डनायकस्य श्रीसच्चिदानन्दस्वरूपस्य सूर्यवंशपावनस्य श्रीमदिक्ष्वाकुकुलवंशोद्भवस्य श्रीरघुमहाराजवर्मणः प्रपौत्राय अजमहाराजवर्मणः पौत्राय दशरथमहाराजवर्मणः पुत्राय चक्रवर्ति सार्वभौमाय श्रीमहाविष्णु अवतारभूताय भरतखण्ड आत्मस्वरूपाय श्रीपट्टाभिरामचन्द्रस्वामिने नमः। राघवाय ददौ वायुर्वासवेन प्रचोदितः। सर्वरत्नसमायुक्तम् मणिभिश्च विभूषितम्। मुक्ताहारम् नरेन्द्राय ददौ शक्रप्रचोदितः। प्रजगुर्देव गन्धर्वाननृतुश्चाप्सरो गणाः। अभिषेके तदर्हस्य तदा रामस्य धीमतः। भूमिः सस्यवती चैव फलवन्तश्च पादपाः। गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे। सहस्रशतमश्वानाम् धेनूनाम् च गवाम् तथा। ददौ शतवृषान् पूर्वम् द्विजेभ्यो मनुजर्षभः। 30 कोटीर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः। नानाभरणवस्त्राणि महार्हाणि च राघवः। अर्करश्मिप्रतीकाशाम् काञ्चनीम् मणिविग्रहाम्। सुग्रीवाय स्रजम् दिव्याम् प्रायच्छन्मनुजाधिपः। वैदूर्यमयचित्रे च चन्द्ररश्मिविभूषिते। वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ। मणिप्रवरजुष्टम् तम् मुक्ताहारमनुत्तमम्। सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम्। अरजे वाससी दिव्ये शुभान्याभरणानि च। अवेक्षमाणा वैदेही प्रददौ वायुसूनवे। अवमुच्यात्मनः कण्ठाद्धारम् जनकनन्दिनी। अवैक्षत हरीन् सर्वान् भर्तारम् च मुहुर्मुहुः। तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजा। प्रदेहि सुभगेहारम् यस्य तुष्टासि भामिनी। अथ सा वायुपुत्राय तम् हारमसिते क्षणा। तेजोधृतिर्यशोदाक्ष्यम् सामर्थ्यम् विनयो नयः। पौरुषम् विक्रमो बुद्धिर्यस्मिन्नेतानि नित्यदा। हनूमांस्तेन हारेण शुशुभे वानरर्षभः। चन्द्रांशुचय गौरेण श्वेताभ्रेण यथाचलः। सर्वे वानरवृद्धाश्च ये चान्ये वानरोत्तमाः। वासोभिर्भूषणैश्चैव यथार्हम् प्रतिपूजिताः। विभीषणोऽथ सुग्रीवो हनूमान् जाम्बवांस्तथा। सर्वे वानरमुख्याश्च रामेणाक्लिष्टकर्मणा। यथार्हम् पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः। प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम्। ततो द्विविधमैन्दाभ्याम् नीलाय च परम् तपः। सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः। दृष्ट्वा सर्वे महात्मानस्ततस्ते वानरर्षभाः। विसृष्टाः पार्थिवेन्द्रेण किष्किन्धाम् समुपागमन्। सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनम्। पूजितश्चैव रामेण किष्किन्धान् प्राविशत्पुरीम्। विभीषणोऽपि धर्मात्मा सहतैर्नैरृतर्षभैः। लब्ध्वा कुलधनम् राजा लङ्काम् प्रायान्महायशाः। सराज्यमखिलम् शासन्निहतारिर्महायशाः। राघवः परमोदारः शशास परया मुदा। उवाच लक्ष्मणम् रामो धर्मज्ञम् धर्मवत्सलः। आतिष्ठ धर्मज्ञ मया सहे माम् गाम् पूर्वराजाध्युषिताम् बलेन। तुल्यम् मया त्वम् पितृभिर्धृता याताम् यौवराज्ये।